सर्वेभ्यो नमस्कारः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते। 54तमः श्लोकः। पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैररुणधवलश्यामरुचिभिः नदशोणो गङ्गातपनतनयेति ध्रुवममुम् त्रयाणां तीर्थानामुपनयसि सम्भेदमनघम्। पदच्छेदः। पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामित्रैः नेत्रैः अरुणधवलश्यामरुचिभिः नदः शोणः गङ्गा तपनतनया इति ध्रुवम् अमुं त्रयाणां तीर्थानाम् उपनयसि सम्भेदम् अनघम्। अन्वयः। हे पशुपतिपराधीनहृदये दयामित्रैः अरुणधवलश्यामरुचिभिः नेत्रैः शोणः नदः गङ्गा तपनतनया इति त्रयाणां तीर्थानाम् अमुम् अनघं सम्भेदं नः पवित्रीकर्तुम् उपनयसि ध्रुवम्। नेत्रत्रैवर्ण्यं पुनः उत्प्रेक्ष्यते। हे पशुपतिपराधीनहृदये। पशुपतिः महादेवः शिवः तेन पराधीनं परतन्त्रं हृदयं यस्याः सा सम्बुद्धौ पशुपतिपराधीनहृदये हराकृष्टचित्ते महादेव परतन्त्रे शिवाय समर्पितहृदये त्वं नेत्रैः त्रयाणां तीर्थानां सम्भेदं नः पवित्रीकर्तुम् उपनयसि त्वं भगवति त्वं दयामित्रैः नेत्रैः दयामित्रं येषां तैः दयार्द्रैः कारुण्यपूर्णैः कृपावद्भिः दयारसनिबद्ध सौहार्दैः नेत्रैः पुनः अरुणधवलश्यामरुचिभिः नेत्रैः अरुणधवलश्यामरुचयः येषां तैः रक्तशुभ्रनीलकान्तिकलितैः नेत्रैः। पूर्वस्मिन् श्लोके वयम् अधीतवन्तः विभक्तत्रैवर्ण्यम् इति। अरुणत्वं रक्तराजिषु धवलत्वम् अपाङ्गभागे श्यामत्वं कृष्णमण्डले इति त्रिधा वर्णविन्यासेन शोभमानैः नेत्रैः अथवा वामनेत्रे रजोगुणस्य प्राधान्यम् इत्यस्मात् आरुण्यम् दक्षिणे सत्त्वगुणस्य प्राधान्यम् अतः धवलत्वं मध्ये तमसः प्राधान्यम् अतः श्यामत्वम् एवम् अरुणधवलश्यामरुचिभिः नेत्रैः नयनैः त्वं नेत्रैः शोणः नदः गङ्गा तपनतनया इति त्रयाणां तीर्थानां सम्भेदम् उपनयसि। शोणः नदः नदशब्देन अत्र नदी एव लक्ष्यते इति केचन आचार्याः सूचयन्ति। सा च सरस्वती इति। सरस्वती रजोरूपा पुराणे रजोरूपवर्णनात्। अथवा शोणः तदाख्यः रक्तवर्णो नदः पुंप्रवाहः नदः सिन्धु भैरव शोण दामोदर ब्रह्मपुत्रादिः। हिरण्यवाहो नाम नदविशेष इति केचन आचार्याः सूचयन्ति। यद्यपि शोणस्य रक्तवर्णो नास्ति तथापि शोणनाम्ना शब्दबलेन रक्तमिति। शोणः नदः गङ्गा भागीरथी श्वेतवर्णा तपनतनया तपनस्य तनया सूर्यपुत्री कालिन्दी नीलवर्णा इति कविप्रसिद्धिः इति इत्येवं शोणः नदः गङ्गा तपनतनया इति त्रयाणां तीर्थानां पुण्यजलानां जगत्प्रसिद्धानां तेषाम् अमुम् अनघं सम्भेदम् उपनयसि। अमुं परिदृश्यमानम् अनघं सम्भेदं न अघम् अनघं पापरहितं
पापमोचकम् अघापनोदकम् पवित्रं हृद्यं सम्भेदं नदीसङ्गमम् अन्योन्यमेलनम् यः प्रयागे अस्ति तं सम्भेदम् उपनयसि त्रिवेणीसङ्गमः इति उच्यते। इदानीं महाकुम्भमेला तत्र प्रचलति खलु। तं सम्भेदम् उपनयसि त्वं सम्पादयसि। किमर्थं त्वं तव नेत्रैः त्रयाणां तीर्थानां सम्भेदम् उपनयसि? नः पवित्रीकर्तुम् अस्मान् भक्तजनान् पवित्रीकर्तुम् अपवित्रान् पवित्रान् सम्पद्यमानान् कर्तुम्। पवित्रीकर्तुम् इत्यत्र च्विः प्रत्ययः। पावयितुम् उपनयसि त्वं सम्पादयसि समीपगतं करोषि प्रापयसि। नेत्रेषु त्रैवर्ण्यमस्ति। शोणस्य अरुणत्वात् गङ्गायाः धवलत्वात् यमुनायाः श्यामलत्वात् नेत्रैः त्रयाणां तीर्थानां सम्भेदं समीपगतं करोषि इति। उपनयसि ध्रुवं सत्यं दृढं मन्ये। त्वं भक्तवत्सलत्वात् नेत्रैः त्रयाणां तीर्थानां सम्भेदं परस्परमेलनं नः पवित्रीकर्तुम् उपनयसि। स्वभावसिद्धस्य नयनगतरेखात्रितयस्य सितासितरक्तवर्णात्मकस्य गङ्गा यमुना सरस्वती सङ्गमत्वेन उत्प्रेक्षा अत्र। आरुण्येन शोणोपमा धवलतया गङ्गोपमा श्यामतया यमुनोपमा। पापनिवारणार्थं ये त्रिवेणीसङ्गमे स्नातुं न शक्नुवन्ति ते देव्याः नेत्रदर्शनेन पवित्राः भवन्ति इति ध्वन्यते। पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैररुणधवलश्यामरुचिभिः नदशोणो गङ्गातपनतनयेति ध्रुवममुम् त्रयाणां तीर्थानामुपनयसि सम्भेदमनघम्। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।